विश्वतो लब्धासो अपरितास उद्विद देवानो यत सदमिद हृदे असन्न प्रायो रक्षितारो दिवे दिवे देवानां भद्रा सुमते रुजूयताम् देवानां रातिरविनो निवर्तताम् देवानां सख्यमुपसेदिमा वयम् देवान् आयु प्रतिरन्तु जीवसे तान् पूर्वया निविदा भूमहे वयम् अगम् मित्रमदितिम् दक्षमश्रितम् अर्यमणम् वरुणम् सोममश्विना सरस्वती न सुभगामयस्करत तन्नो वातो मयो भुवातु भेषजम् तन्माता पृथिवी तत्पिताद्यो तद्ग्रावाण सोमसुतो मयो भुवस्तदस्विना शृणुतम् धिष्णायुवम् तमीशानम् जगतस्तस्तुषस्पतिम् धियम् जिन्वमवसे भूमहे वयम् भूषानो यत वेदसाम सद्हृदे रक्षिता पायुरदग्ध स्वस्तये स्वस्ति न इन्द्रो वृतस्रवा स्वस्ति न पूषा विश्ववेदा स्वस्ति न स्ताक्षो अरिश्रमेमि स्वस्ति नो बृहस्पति ददातु वृषदस्वा मरुत वृष्णी मातर शुभम् यावानो विदधे सुजग्मय अग्निजिह्वा मनवः सूरचक्षसो विश्वे नो देवा अवसागमन्यः भद्रम् कर्णे विश्रूयाम देवा भद्रम् पश्येमाक्षभिर्यजत्रा स्थिरैरङ्गे स्तुष्टुवां सस्तनूभिर्यशेम देवहितम् यदायु शतमिन्नु शरदो मन्ति देवा यत्रा नश्चक्रा जरसन्तनूनाम् पुत्रासो यत्र वितनो भवन्ति मानो मध्यारीरिषतायुर्गन्तो यो शान्तिरन्तरिक्षम् शान्ति पृथिविशान्ति प्रापश्शान्ति रोषदयशान्ति वनस्पतयशान्ति विश्वे देवाशान्ति ब्रह्मशान्ति सर्वम् शान्ति शान्तिरेव शान्ति सामा शान्तिरेति एवारेव एवायज्ञे एवाहिन्द्रः एवाहि भूषन् एवाहि देव पूर्णमद पूर्णमिदम् पूर्णात् पूर्णमुदस्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः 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 हरिः ॐ।